चतुर्विंशतितत्त्वोत्पत्तिप्रकारं वक्ष्यामः। ब्रह्माश्रया सत्त्वरजस्तमो गुणात्मिका माया अस्ति। ततः आकाशः सम्भूतः, आकाशात् वायुः, वायोस्तेजः, तेजस आपः, अद्यः पृथिवी। एतेषां पञ्चतत्त्वानां मध्ये आकाशस्य सात्विकांशात् श्रोत्रेन्द्रियं सम्भूतम्, वायोः सात्विकांशात् त्वगिन्द्रियं सम्भूतम्, अग्नेः सात्विकांशात् चक्षुरिन्द्रियं सम्भूतम्, जलस्य सात्विकांशात् रसनेन्द्रियं सम्भूतम्, पृथिव्याः सात्विकांशात् घ्राणेन्द्रियं सम्भूतम्। तेषां पञ्चतत्त्वानां समष्टिसात्विक अंशात् मनोबुद्ध्यहङ्कारचित्त अन्तःकरणानि सम्भूतानि। संकल्पविकल्पात्मकं मनः, निश्चयात्मिका बुद्धिः, अहंकर्ता अहंकारः, चिन्तनकर्तृचित्तम्, मनसो देवता चन्द्रमा, बुद्धिर्ब्रह्मा, अहंकारस्य रुद्रः, चित्तस्य वासुदेवः। एतेषां पञ्चतत्त्वानां मध्ये आकाशस्य राजसांशात् वागिन्द्रियं सम्भूतम्, वायोः राजसांशात् पाणीन्द्रियं सम्भूतम्, वह्नेः राजसांशात् पादेन्द्रियं सम्भूतम्, जलस्य राजसांशात् उपस्थेन्द्रियं सम्भूतम्, पृथिव्या राजसांशात् गुदेन्द्रियं सम्भूतम्। एतेषां समष्टिराजसांशात् पञ्चप्राणा सम्भूताः। एतेषां पञ्चतत्त्वानां तामसांशात् पञ्चीकृतपञ्चतत्त्वानि भवन्ति। पञ्चीकरणं कथमिति चेत् एतेषां पञ्चमहाभूतानां तामसांशस्वरूपम् एकमेकं भूतं द्विधा विभज्य एकमेकमर्धं पृथक् तूष्णीं व्यवस्थाप्य अपरमपरमर्धं चतुर्धा विभज्य स्वार्धमन्येषु अर्धेषु स्वभागचतुष्टयसंयोजनं कार्यं तदा पञ्चीकरणं भवति। एतेभ्यः पञ्चीकृतपञ्चमहाभूतेभ्यः स्थूलशरीरं भवति। एवं पिण्डब्रह्माण्डयोः ऐक्यं सम्भूतम्।